వెల్కమ్ టు ఈపీజీ పాఠశాల. ఈపీజీ పాఠశాల పక్షతః సర్వేషాం సర్వాసాం చ స్వాగతం వ్యాహరామి. విషయ భవతి లఘు శబ్దేందు శేఖర గ్రంథస్య సంజ్ఞా ప్రకరణం. ఇదం ప్రథమం పత్రం. అద్య ఆలోచ్య విషయ భవతి సుక్తిగంతం పదం హలోనంతరా సంయోగ ఇతి సూత్రద్వయం ఆధారీకృత్య చర్చా కరిష్యతే. పాఠస్య ముఖ్యాంశాః ఏవం భవంతి. సుప్తిగంతం పదం ఇతి సూత్రే సుప్ ఇత్యస్య అర్థవిచారः, తదంతగ్రహణస్య ప్రయోజనం, పదానాం సముదాయస్య సంజ్ఞా న భవతి, సంజ్ఞావిధౌ పరిభాషాయాः ఫలం, హలోనంతరా సంయోగः इति सूत्रस्य अर्थः द्वयोः बहूनां वा संयोगसंज्ञा. आदौ सुप्तिङन्तं पदम् इति सूत्रविषये विचारः करिष्यते. उपक्रमः. प्राचीनकालादारभ्य पदविभागविषये विस्तृतविचारः कृतः आचार्यैः. केचन पदविभागस्य प्रकारद्वयं, केचन प्रकारचतुष्टयं च स्वीकुर्वन्ति. प्रातिशाख्ये चत्वारि पदजातानि इति उक्तं, नामाख्यात उपसर्गनिपाताश्च इति. पाणिनिमते पदं द्विविधं, सुबन्तं तिङन्तं च. येन अर्थः परिच्छिद्यते तत् पदम् इति भर्तृहरिणा उक्तं. नैयायिकानां मते सक्तं पदं. वाजसनेय प्रातिशाख्ये अर्थः पदम् इति. नेक्स्ट. पदसंज्ञा निमित्तं पाणिनिना चत्वारि सूत्राणि प्रणीतानि. सुप्तिङन्तं पदं नाक्येः शिति च स्वादिषु असर्वनामस्थाने इति. प्रक्रिया योग्य पदस्य प्रतिपादनाय त्रीणि सूत्राणि उदिष्टानि सन्ति. व्यवहार योग्य पदस्य कृते सुप्तिङन्तं पदम् इति सूत्रं प्रणीतं. साधारण व्यवहारे, शास्त्रीय व्यवहारे, प्रक्रियायां च अस्य व्यवहारो दृश्यते. न केवला प्रकृतिः प्रयोक्तव्या, न केवलं प्रत्ययः प्रयोक्तव्यः इति भाष्यवचनात् प्रकृति प्रत्ययोः प्रयोग विधेयः. अपदं न प्रयुञ्जित इति वचनम् अस्ति. अतः पदस्य आवश्यकताम् अनुभूय सुप्तिङन्तं पदम् इति सूत्रं प्रणीतं पाणिनिना. अधुना सूत्रार्थः उपस्थाप्यते. पदसंज्ञा विधायकम् इदं सूत्रं सुप् च तिङ् च तयोः इतरेतरयोगद्वन्द्वे सुप्तिङौ इति. सुप्तिङौ अन्तौ अन्ता अवयवौ यस्य शब्दस्वरूपस्य तत् सुप्तिङन्तं. द्वन्द्वान्ते श्रूयमाणं पदं प्रत्येकम् अभिसंबध्यते इति न्यायेन अन्तशब्दस्य प्रत्येकम् अन्वयः. सुबन्तं तिङन्तं च इति अर्थः. द्वन्द्वगर्भ बहुव्रीहि समासः. सुप्तिङन्तं प्रथमान्तं पदं, पदं प्रथमान्तं. द्विपदात्मकं सूत्रमिदं. पदं भवति संज्ञा, सुप्तिङन्तं संज्ञे. सुप्तिङन्तम् उद्दिश्य पदं विधेय. सुबन्तं
तिङन्तं च पदसंज्ञं स्यातिति सूत्रार्थः निष्पद्यते। अत्र सुप् इत्यस्य अर्थविचारः क्रियते। सुप्तिङन्तं पदम् इति सूत्रे सुप् इति वर्तते। सुप् पदेन कस्य बोधः भवति इति विचारे सुप् इति प्रत्याहारः। सुप् इति सप्तमी बहुवचनम्। अत्र संदेहो जायते सुप् पदेन कस्य ग्रहणम् इति। अत्र सूत्रे तिङ् साहचर्यात् सुप् पदेन प्रत्याहारो विवक्षितः, न तो सप्तमी बहुवचनम्। सु इति आरभ्य सुप् इत्यन्तं यावत् 21 प्रत्ययाः संगृहीताः। सुप् प्रत्याहारश्च न कपः पकारेण भवति। यदि स्यात् तर्हि स्वादिषु असर्वनामस्थाने इत्यादौ स्वादिपदं विहाय कप्पर्यन्तस्य संग्राहकत्वेन सुप् पदमेव प्रयुञ्जीत। परन्तु पाणिनिना एतादृशः प्रयोगः न कृतः। अतो न कपः पकारेण प्रत्याहारः बोध्यः। सुप् प्रत्याहार ग्रहणे प्रमाणम् उपस्थाप्यते। सुप् इति सुपः पकारेण प्रत्याहारः व्याख्यानात् इति नागेशेन उक्तम्। यदि प्रतिपदोक्तत्वात् सप्तमी बहुवचनस्य ग्रहणं स्यात् तर्हि केवलं तदन्तस्य पदसंज्ञा स्यात्। एवं च ङि सम्बुद्ध्योः पदत्वं न स्यात्। तथा च हे राजन् इत्यादयः प्रयोगाः न सिद्ध्यन्ति। एवं च उभयोः न लोपनिषेधाय कृतं न ङि सम्बुद्ध्योः इति सूत्रं व्यर्थं स्यात्। अनेन व्याख्यानेन ज्ञायते यत् सुप् इति सप्तमी बहुवचनान्तं न गृह्यते, किन्तु सुप् प्रत्याहारः इति सिद्धान्तः। सूत्रे तदन्तग्रहणं व्यर्थम् इति शङ्कायाति। प्रत्ययग्रहणे यस्मात् स विहितः तदादेः तदन्तस्य ग्रहणम् इति परिभाषया तदादेः तद्विशेष्यक तदन्तस्य च उपस्थितिर्भवति। अत्र तदादि शब्द स्वरूपं विशेष्यं सुप्तिङ्गश्च विशेषणम्। अतः विशेषणे तदन्त विधौ सुबन्त तिङन्तयोः इत्यर्थः लभ्यते। अतः सूत्रे अंतग्रहणं किमर्थम् इति शंका उदेति। अस्याः शंकायाः समाधानं क्रियते अधुना। वस्तुतः प्रत्ययग्रहण परिभाषया विशेषणे तदन्त विधौ सुप्तिङन्तं पदम् इति सूत्रे अंतग्रहणं व्यर्थम्। व्यर्थं सत् तत्सामर्थ्यात् संज्ञा विधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति परिभाषा ज्ञाप्यते। संज्ञा विधायक सूत्रे यत्र प्रत्ययग्रहणम् अस्ति तत्र तदादिं विशेष्यं विधाय प्रत्ययग्रहण परिभाषया यः तदन्त विधिः क्रियते स न भवति। परिभाषायाः फलम् उपस्थाप्यते। अस्याः परिभाषायाः स्वीकारे तरप् तमपौघ इत्यादौ न दोषः। तरप् तमपौघ इत्यत्र प्रत्ययग्रहण परिभाषया तरवन्त तदादेः घ संज्ञा प्राप्नोति। तथा च ब्राह्मणी तरा इत्यस्य तरवन्त तदादित्वेन विशिष्टस्य ब्राह्मणी तरा इत्यस्य घ संज्ञायां गौरी ब्राह्मणी तरा इत्यत्र गौरी शब्दस्य घ रूप कल्प इत्यादिना सूत्रेण
ईकारस्य ह्रस्व स्यात्। संज्ञाविधौ प्रत्ययग्रहणे इति परिभाषा स्वीकारात् तरप्तमपौ घ इत्यत्र तदन्त विधेर्न भवति, तेन तमवन्तयोः घ संज्ञा न भवति। अतएव गौरी ब्राह्मणीतरा कुमारी ब्राह्मणीतरा इत्यादौ घरूपकल्प इत्यादीना सूत्रेण गौरी शब्द घटकस्य ईकारस्य कुमारी शब्द घटकस्य ईकारस्य च ह्रस्वो न भवति। एतदेव परिभाषायाः फलम्। परिभाषा ज्ञापन विषये प्राचां मतं विवेच्यते। प्रकृतेः परमेव प्रत्ययो विधीयते। प्रकृतिं विना प्रत्ययानाम् उत्पत्तिः न संभवति। येन विना यस्य अनुपपत्तिः तेन तस्य उपपादकस्य कल्पना इति रीत्या प्रकृति अवयवक समुदायस्य विशेष्यत्वं प्रत्ययस्य विशेषणत्वं सुपपन्नम्। तेन विशेषणे तदन्त विधौ शुवन्तो यः स्वप्रकृति अवयवक समुदाय इति अर्थः उपपद्यते। अतः अंतग्रहणं व्यर्थम् इति प्रतिपादयन्ति प्राचीनाः। प्राचां मतं नागेशेन खंडितम्। अधुना तद् विचार्यते। प्राचां मतं समीचीनं न प्रतिभाति इति नागेशेन उक्तम्। प्राचां मत स्वीकारे इयान् इत्यादौ दोषः प्रसज्येत। यतो हि अत्र प्रत्ययमात्रम् अवशिष्यते। इदं परिमाणं यस्य इति विग्रहे इदं शब्दात् वतु प्रत्यये किमिदभ्यां बोध इति सूत्रेण वकारस्य घकारादेशे आयनेयनीयः इत्यादिना सूत्रेण घकारस्य इ आदेशे ततः इदं किमोरिस्की इति सूत्रेण इदं स्थाने ईशादेशे इयत् इति स्थिते भ संज्ञायां यस्यति च इति सूत्रेण प्रकृति भागस्य ईकारस्य लोपे प्रथमा विभक्तौ एकवचने यान् इति रूपं सिद्ध्यति। अत्र केवलं प्रत्ययमात्रम् इयत् इति अवशिष्यते। तथा च प्रकृतिं विना प्रत्ययस्य उपपत्तिः संभवति। एवं च प्रत्ययेन स्वप्रकृत्यवयवक समुदायस्य आक्षेपः कर्तुं न शक्यते। अतः तदन्तस्य लाभो असंभवः। अतः प्राचां मतं न युक्तम् इति नागेशेन प्रतिपादितम्। संज्ञाविधौ परिभाषा स्वीकारेपि गौरी इत्यत्र ह्रस्वः स्यात् इति शंका आगच्छति। संज्ञाविधौ परिभाषया तरप्तमपौ घः इत्यत्र घ संज्ञायां तदन्त विधि प्रतिषेधे अपि घरूपकल्प इत्यादि विधि प्रदेशे तदन्त विधि भविष्यति। एवं च घन्ते तदादौ इत्यर्थ लाभेन गौरी शब्द घटकस्य ईकारस्य ह्रस्वः प्राप्नोति एव। अतः अनिष्ट रूप दोषः तदवस्थः एवेति पुनरपि शंका आगच्छति। अत्र समाधानं क्रियते। वस्तुतः संज्ञाविधौ प्रत्ययग्रहणे तदन्त विधिर्नास्ति इति परिभाषया तदन्त विधि निषेध सामर्थ्यात् प्रदेशेषु घरूपकल्प इत्यादि विधि सूत्रेषु अपि
तदंत विधिर्न भवति इति स्वीकारे न दोषः। परिभाषायां ज्ञापितायामपि सूत्रे अंतग्रहणं व्यर्थम् इति पुनरपि शंका उदेति। संज्ञाविधौ प्रत्ययग्रहणे तदंत विधिर्नास्ति इति परिभाषा स्वीकारेपि सुप्तिङन्तं पदम् इति सूत्रे अंतग्रहणं व्यर्थं स्यात् इति शंका उदेति। यतः सूत्रे अंतग्रहणाभावेपि शुवन्तस्य तिङन्तस्य च पदसंज्ञा सिद्ध्यति। पदघटित सूत्रेषु पदस्य पदव्यवयेपि इत्यादि सूत्रेषु पदशब्देन सुप्तिङ्गोः ग्रहणं भवति। एतद्द्वयं प्रत्ययमात्र बोधकम्। अतः प्रत्ययग्रहण परिभाषया तदादि विशेष्यक तदंत विधौ सुबन्तं तिङन्तं च इति अर्थः संगच्छते। इत्थम् अंतग्रहणं नावश्यकम् इति शंका। अस्याः शंकायाः समाधानम् अधुना उपस्थाप्यते। वस्तुतः यं शंका न करणीया। यतः श्वादिषु सर्वनामस्थाने इति सूत्रेण विहिता पदसंज्ञा केवल प्रकृतिनिष्ठा। अनेन सूत्रेण श्वादि प्रकृतेः पदसंज्ञा विधीयते। पदत्वस्य प्रकृति प्रत्यय उभय साधारणतया प्रत्ययमात्र ग्रहणत्वाभावेन प्रत्यय ग्रहण परिभाषा न प्रवर्तेत। अतः तदंत विधि अभावेन शुवन्तं तिङन्तं च इति अर्थः नायाति। तथा च अत्र अंतग्रहणम् आवश्यकम्। पदानां समुदायस्य पदसंज्ञा स्यात् इति शंका गच्छति। संज्ञाविधौ प्रत्ययग्रहणे तदंत विधिर्नास्ति इति परिभाषया तदंत विधेः फलाभावात् तत्सहचरितस्य तदादेः इत्यंशस्य अनुपस्थितौ सुबन्तानां तिङन्तानां समुदायस्यापि पदसंज्ञा स्यात् इति शंका आगच्छति। अस्याः शंकायाः समाधानं क्रियते अधुना। वस्तुतः यस्मात् प्रत्ययविधिः तदादि प्रत्ययंगम् इति सूत्रात् सुप्तिङन्तं पदम् इति सूत्रं प्रति यस्मात् प्रत्ययविधिः तदादि इत्यस्य अनुवर्तनं भवति। तेन सुपां तिङ्गां यस्मात् विधानं तदादि तदन्तस्य एव पदसंज्ञा विधीयते। अतः पदानां समुदायात् न पदसंज्ञा। पदसमुदायात् सुप्तिङ्गोः विधानं न भवति। अतः समुदायस्य तदादि तदन्तत्वं नास्ति। एवं च गौर्गच्छति इत्यत्र पदसमुदायस्य तिङन्त तदादित्वाभावात् पदसंज्ञा न भवति। यस्मात् प्रत्ययविधिः इत्यस्य अनुवर्तने यानित्यत्र दोषः आपतति। कृत्तदित समासश्च इति सूत्रेपि यस्मात् प्रत्ययविधि इति सूत्रस्य उपस्थितिः स्यात्। यतः कृत्तधित प्रत्ययानाम् अत्र ग्रहणं भवति। तथा च कृदन्तपदादेः तदितान्त तदादिश्च प्रातिपदिक संज्ञा भविष्यति। एवं च इयानित्यत्र प्रकृतिभागस्य इयत् इत्यस्य प्रातिपदिक संज्ञा न भविष्यति इति शंका। यतः इयानिति तदितमात्रमेव न तु तदितान्त तदादि इति। अत्र समाधानम् उपस्थाप्यते। वस्तुतः इयानित्यादौ प्रकृतिरहिते तदादि तदन्तत्वं व्यपदेशिवत भावेन संपाद्य
पद संज्ञा विधेय। यत्र यद्यपि तदितांत तदादित्वम अशास्त्रीयत्वम न केनापि सूत्रेण कृतः धर्मः अशास्त्रीयः तथापि व्यपदेशिवते कस्मिनिति परिभाषया अशास्त्रीय धर्मस्यापि अतिदेशो भवति। इयाय इत्यादौ व्यपदेशिवत भावेन अशास्त्रस्यापि एकाच्त्वादि धर्मस्य अतिदेशो दृश्यते। अतः शास्त्रीयस्य एव धर्मस्य अतिदेशः इति नियमो नास्ति। तथा च यत् इत्यस्य प्रत्ययमात्रस्यापि तदितांत तदादि व्यपदेशिवत भावेन सिद्ध्यति। असहाये एव व्यपदेशिवत भावः इत्यस्मिन् विषये विचारः क्रियते। असहाय एव व्यपदेशिवत भावस्य प्रवृत्तिर्भवति न तु ससहाय। अतएव हरीषु इत्यत्र सुमात्रस्य व्यपदेशिवत भावेन सुबंत तदादित्वं स्वीकृत्य पद संज्ञा जाता। ततः सात पदाद्यो इत्यनेन पदादित्वात् सत्वस्य निषेधो न भवति। यतः प्रकृति द्वारा विशिष्टस्य सुबंतत्व संभवेन ससहायत्वमेव अस्ति। अशास्त्रीय धर्मे अतिदेशात् एव इयतीति शब्दस्य बत्वन्त तदादित्वं स्वीकृत्य बत्वन्तात् स्वार्थे द्वयसज मात्र चौ बहुलम इति वार्तिकेन मात्रच प्रत्ययो विधीयते। एवं च यन मात्रम इति प्रयोगः सिद्ध्यति। असहाये व्यपदेशिवत भाव स्वीकारे भाष्य संगति स्यात् इति शंका आगच्छति। असहाये व्यपदेशिवत भाव स्वीकारे निजौ चत्वारः एकाचः इति भाष्यस्य विरोधो भवति। तत्र भाष्ये नीच ईच नी इ एते चत्वारः एकाचः इति उक्तम्। तत्र नीच ईच नी एतेषु त्रिषु ईकार रूप अच प्रत्येकं समुदायेषु अन्य पदार्थेषु भवितुम् अर्हति। परन्तु ईकारे ईकार रूप अच कथं स्यात् स्वस्मिन् स्वस्य ब्रूते। अत्र क्रमेण त्रयाणाम् एकाचत्वेपि चतुर्थस्य इकारस्य एकाचत्वाभावात् चत्वारो एकाचो न संभवति। चतुर्थस्य इकारस्य असहायत्वाभावात् व्यपदेशिवत भावो भवितुं नार्हति। अत्र समाधानं प्रदत्तं नागेशेन। असहाय व्यपदेशिवत भावः इति पर्यालोचनं विना निजौ चत्वारः एकाचः इति प्रयोगः कृतः भाष्यकारैः। तस्मात् एषा एकदेशिनः उक्तिः, अतः न भाष्य विरोधः। असहाय व्यपदेशिवत भावः इति भाष्यान्तरं लभ्यते, तदधुना उपस्थाप्यते। असहायेपि व्यपदेशिवत भावो भवति इति आदे च उपदेशे इति भाष्यात् ध्वन्यते। तत्र हि ढौकते इत्यत्र व्यपदेशिवत भावेन ढौ इत्यस्य औकारस्य एजन्तत्वात् आदे च उपदेशे असीति इति सूत्रेण आत्वं प्राप्नोति इति शंका कृता। एवं च हतः इत्यत्र तस्यानुदात्तेन इत्यादिना सूत्रेण अनुदात्त स्वरः न प्राप्नोति इति आशंक्य
अर्थवता व्यपदेशीवत भावः इत्यनेन समाहितम्। अर्थात यो हि वर्णः अर्थवान तेन व्यपदेशीवत भाव। अर्थबोधक शब्देन व्यपदेशिना मुख्य व्यवहारवता सदृशो व्यवहारो गम्यते। अर्थवता इत्यनेन असहायत्वं लक्ष्यते। इत्थम् अस्य सूत्रस्य व्याख्यानं सम्पन्नम्। अधुना पाठ्यस्य सारः उपस्थाप्यते। सुप्तिङन्तं पदम् इति पदसंज्ञा विधायकं सूत्रम्। सुप् च तिङ च सुप्तिङ्गौ इतरेतर योगद्वन्द्वः। सुप्तिङ्गौ अन्तौ अन्त अवयवौ यस्य शब्दस्वरूपस्य तत्सुप्तिङन्तं बहुव्रीहि समासः। सुप् च इति प्रत्याहारः न तु सप्तमी बहुवचनं। प्रत्ययग्रहण परिभाषया तदन्तलाभे सूत्रे अंतग्रहणं व्यर्थम्। अंतग्रहणं व्यर्थीभूय संज्ञाविधौ प्रत्ययग्रहणे तदन्तविधिर्नास्ति इति परिभाषां ज्ञापयति। संज्ञाविधौ परिभाषा स्वीकारात् गौरी ब्राह्मणितरा इत्यत्र ह्रस्वो न भवति। संज्ञाविधौ इति परिभाषया विधिप्रदेशेपि तदन्तविधिः न पदानां समुदायस्य पदसंज्ञा न भवति। यानित्यत्र व्यपदेशिवत भावेन तदादि तदन्तत्वं स्वीकृत्य पदसंज्ञा विधेया असहाये व्यपदेशिवत भावो भवति। अधुना यत् द्वितीयं सूत्रं हलोऽनन्तरः संयोगः इति तस्य सूत्रस्य व्याख्यानं क्रियते। आदौ उपक्रमः। संस्कृत व्याकरणे संयुक्तवर्णार्थं संयोग संज्ञायाः व्यवहारो विहितः पाणिनिना। एतदर्थं हलोऽनन्तरः संयोगः इति सूत्रं प्रणीतं पाणिनिना। अत्र सूत्रे हलः इति पदं बहुवचने विद्यते। जयादित्यस्य मते जातौ बहुवचनं, नागेशमते बहुवचनं सौत्रं। भिन्नजातीयैः अद्भिः अव्यवहिताः श्लिष्टोच्चारिताः हलः संयोगसंज्ञकाः भवन्ति। अतः व्यञ्जनानां सम्मेलनं संयोगसंज्ञं भवति। इयं महती संज्ञा भवति। द्वयोः बहुनां वा व्यञ्जनानां संयोगसंज्ञा भवति। अधुना सूत्रार्थः विविच्यते। संयोगसंज्ञा विधायकं सूत्रम् इदम्। अत्र सूत्रे त्रीणि पदानि सन्ति। हलः प्रथमान्तम्, अनन्तराः प्रथमान्तम्, संयोगः प्रथमान्तम्। अंतरशब्दस्य बहवो अर्थाः सन्ति। अवकाश, अवधि, परिधान, छिद्र आत्मीयादि अर्थेषु अंतरशब्दस्य प्रयोग दृश्यते। अत्र छिद्रवाची एव अंतरशब्दो गृह्यते, अन्यार्थः न संभवति। यदि विज्ञायते अविद्यमानम् अंतरं येषामिति अवग्रहे संयोगसंज्ञा न प्राप्नोति। द्वयोः वर्णयोः मध्ये मात्राकालः अवग्रह। अविद्यमानम् अंतरं छिद्रं वर्णशून्यकालो मध्ये येषां ते अनन्तराः। अर्धमात्राधिककाल व्यवधान शून्य इत्यर्थः। नयोऽस्ति अर्थानां वाच्यवाचोत्तरपदलोपः इति वार्तिकेन विद्यमान पदस्य लोपः भवति। अतः अज्भिः अव्यवहिता हलः संयोगसंज्ञाः स्युः इति सूत्रार्थः। हल समुदायस्य संयोगसंज्ञा भवति इति विषये विचारः उपस्थाप्यते। गर्गाः शतं दण्ड्यन्ताम् अर्थिनश्च राजानो हिरण्येन भवन्ति
इति न्यायो भाष्ये उक्तः। अस्य अयम् अभिप्रायो यत् एकैकस्य गर्गस्य शतेन रूप्यकैः दण्डो न विधीयते, किन्तु गर्गाणां समुदायो दण्ड्यते। एवं च हलोनन्तरः संयोगः इत्यत्र हल समुदायः संयोगसंज्ञको भवति, परन्तु प्रत्येकं संयोगसंज्ञा न भवति। सूत्रे अनन्तरपदग्रहणम् अपि अत्रार्थे प्रमाणम्। नास्ति अनन्तरा व्यवधानं येषाम् इत्यर्थकस्य अनन्तर शब्दस्य व्यवधान शून्यार्थकत्वं प्रतीयते। द्वयोः मध्ये व्यवधानं संभवति, केनापि अन्येन व्यवधानं भवति। एकस्य वर्णस्य केनापि व्यवधानं न दृश्यते। अतः द्वयोरेव संयोगसंज्ञा न तु प्रत्येकम् इति सिद्धान्तः। हलः प्रत्येकं संयोगसंज्ञा इति शंका याति। हलः प्रत्येकं संयोगसंज्ञा अनन्तराश्च संयोजकसंज्ञा स्युः, अथवा अविद्यमानं सत् इतर व्यावर्तकत्वम् उपलक्षणम्। काकवन्तो रामस्य गृहा इत्यत्र काकः उपलक्षणम्। एवं च अत्र सूत्रे अनन्तरापदम् उपलक्षणम्। तथा च क्वचित् वर्णद्वयस्थले आनन्तर्यस्य संभवेन समुदायस्य संयोगसंज्ञा। उपलक्षण स्वीकारे समुदाय घटकस्य एकस्य हलोपि संयोगसंज्ञा भविष्यति इति शंका आयाति। अत्र समाधानम् उपस्थाप्यते। अत्र अनन्तरः इति हलः विशेषणं, किन्तु स्वातन्त्र्येण संज्ञायाः उद्देश्यं न भवति। अतः आनन्तर्यं विशेषणमेव न तु उपलक्षणम्। अनन्तरा पदं संज्ञाकोटौ प्रविष्टं भूत्वा अन्यस्य व्यावर्तकं भवति। संयोगः इति महासंज्ञया समुदायस्य संज्ञा इति प्राचाम्मतम् उपस्थाप्यते। संयोगः इति महति संज्ञा, महत्याः संज्ञायाः करणात् अन्वर्थ संज्ञा विज्ञायते। व्युत्पत्तिलभ्यार्थ विशिष्टा संज्ञा अन्वर्थ संज्ञा। तथा च संयुज्यन्ते वर्णाः यत्र इति व्युत्पत्त्या संयोग शब्दः निष्पद्यते। अनेन द्वयोः संज्ञेति प्राप्यते। मतमिदं नागेशेन प्रत्याख्यातम्। एतन्मतं नागेशेन खण्डितम्। यथा घटपटौ संयुज्येते यत्र इत्यादौ समास घटक पदार्थातिरिक्तस्य अन्य पदार्थस्य प्रतीतिर्भवति। अर्थात् घटपटादि भिन्नः प्रासादादिः बोध्यते। तथात्रापि संयोग संज्ञायां तद्वर्ण घटितस्य तदतिरिक्तस्य वाक्यात्मक समुदायस्य ग्रहणेन हल समुदायस्य संज्ञा न स्यात्। महासंज्ञा तु प्राचां मतेन नागेशेन महासंज्ञा न स्वीकृता। समुदायस्य संयोग संज्ञा स्वीकारातेव सुदृश्यत भाति इत्यत्र संयोगान्तस्य लोपः इति सूत्रेण दकारस्य लोपो न भवति। दकारमात्रे संयोग न वर्तते। भकारेण साकं संयोग संज्ञाकरणे संयोगान्तं नास्ति। हलः इति बहुवचनस्य उपपत्तिः न स्यात् इति शंका गच्छति। हलोनन्तरा संयोगः इति सूत्रे हलः इत्यत्र बहुवचनेन
निर्देशः कृतः पाणिनिना, परंतु हल्त्वजातेः ऐक्यात् जातिपक्षे एकवचनेन निर्देशः कर्तव्यः। व्यक्तिपक्षे हलः इति यद्यपि बहुवचनस्य उपपत्तिर्भवति, तथापि द्वयोः हलोः संयोगसंज्ञा न प्राप्नोति, बहुनामेव संयोगसंज्ञा स्यात्। अतः बहुवचन निर्देशो न युक्तः इति शंका आयाति। अधुना समाधानं क्रियते। हलः इत्यत्र श्रौत्रत्वात् बहुवचनम् इति नागेशेन समाहितम्, अर्थात बहुवचनं न विवक्षितम्। अथवा हलौ च हलश्च इति एकशेषः करणीयः। द्विवचनान्त बहुवचनान्तयोः एकशेषकरणेन बहुवचनस्य उपपत्तिः भवति। तथा च हल्द्वयस्य अनेकेषां हलां च संयोगसंज्ञायाः प्रत्यर्भवति। प्राचीनमते एतत् संभवति, परन्तु नागेशमते बहूनां संयोगसंज्ञा न भवति। द्वयोः संयोगसंज्ञायाः फलं विविच्यते। द्वयोः संयोगसंज्ञेति पक्षे शिक्षा इत्यत्र क श इति हल्द्वयस्य संयोगसंज्ञायां गुरोश्च हलः इति सूत्रेण अप्रत्ययः सिद्ध्यति। परस्मिन् संयोगे सति पूर्वस्य सिक् धातुः ईकारस्य संयोगे गुरुः इति गुरुसंज्ञायां सिक्ष धातुः गुरुमान् भवति। बहूनामेव संयोगसंज्ञापक्षे संयोगसंज्ञा न स्यात्, बहूनां संयोगसंज्ञाभावः इति निरूप्यते। यत्र तु बहवो हलः शिष्टाः तत्रापि द्वयोः संयोगसंज्ञा भवति, न तु बहूनामिति नागेशेन प्रतिपादितम्। अर्थात यत्र बहूनां हलाम् अव्यवधानेन उपस्थितिः तत्रापि द्वयोः वर्णयोरेव संयोगसंज्ञा विधीयते। स्कोः संयोगाद्योरन्ते च इति सूत्रेण झलि परे यः संयोगः तदाद्योः शकार ककारयोः लोपविहितः, परन्तु स न संभवति। झल सहितस्य अन्य हलवर्णद्वयस्य संयोगसंज्ञायां संयोगः झल परो न स्यात्। सर्वत्रैव झल सहितस्य संज्ञायाः प्राप्तिर्भवति। अतः सूत्रवैयर्थ्यभिया बहूनां संज्ञा नेति युक्तम्। द्वयोः संयोगसंज्ञापक्षे तृतीयस्य हलोः झल रूपत्वे सूत्रं चरितार्थम्। मग्नः इत्यत्र मस्ज धातोः अक्त प्रत्यय मस्जि न शोह झलि इत्यनेन सकार जकारयोः मध्ये नुमागमे सति सकार नकारयोः संयोगसंज्ञायां जकारस्य जस्त्वं भवति। ततः सकार जकारयोः संयोगे तस्यादिभूतस्य शकारस्य लोपः सिद्धः। अतः फलाभावात् बहूनां संयोगसंज्ञा न भवति इति नागेशस्य मतम्। भाष्येऽपि त्रयाणां संयोगसंज्ञा न भवति इति उक्तम्। आनन्तर्य शब्दार्थः विविच्यते। आनन्तर्यं नाम व्यवधानाभावः। विजातीयेन व्यवधानं स्वीकर्तव्यम्। अतः सिद्धान्तकौमुद्यां लिखितम् अस्ति यत् अज्भिः अव्यवहिता हलः इति। अच इत्यत्र पदान्तचकारस्य
चोह कुः इति सूत्रेण कुत्वे अगभिः इति पाठः कर्तव्यः। भाष्यकृतापि अचो अख्यु इत्यत्र कुत्वं विहितम्। अज्भिः अव्यवहिता इत्यस्य स्थाने स्वरैः अव्यवहिता इति वृत्तिः करणीया आसीत् इति नागेशः वदति। हल्ग्रहणस्य प्रयोजनं विविच्यते। सूत्रे हल्ग्रहणस्य किं प्रयोजनम् इति जिज्ञासायां तितौ देव इति नागेशेन प्रोक्तम्। तितौ न दिव्यति इत्यर्थः। अत्र सूत्रे हल्ग्रहणाभावे अव्यवहितयोः अज्झलोरपि संयोगसंज्ञा स्यात्, तथा च त उ इत्यस्य संयोगसंज्ञा भविष्यति। एवं च ति घटकस्य इकारस्य गुरुसंज्ञायां गुरोरनृतः सूत्रेण प्लुतः स्यात्। अतः तद्वारणाय सूत्रे हल्ग्रहणं कृतम्। इत्थं हलोनन्तरा संयोगः इति सूत्रं व्याख्यातम्। अधुना पाठ्यस्य सारः उपस्थाप्यते। संयोगसंज्ञा विधायकं सूत्रमिदम् अविद्यमानम् अन्तरं व्यवधानं येषां ते अनन्तराः बहुव्रीहिसमास। व्यवधानं च विजातीयम् एव। अज्भिः अव्यवहिता हलः संयोगसंज्ञा स्युः इति सूत्रार्थः। समुदायस्य एव संयोगसंज्ञा न तु प्रत्येकं। संयुज्यन्ते वर्णा यत्र इति व्युत्पत्त्या संयोगसंज्ञा महासंज्ञा भवति। संयोग इति महासंज्ञया समुदायस्य संज्ञा इति प्राचां मतम्। अनन्तरा इति हलः विशेषणम्। हलः इति सौत्रत्वात् बहुवचनम्, अथवा हलौ हलश्च इति एकशेषेण बहुवचनम्। द्वयोः द्वयोः संयोगसंज्ञा न तु बहूनां संयोगसंज्ञा। द्वयोः संयोगसंज्ञायाः फलं शिक्षा इत्यत्र अप्रत्ययसिद्धः। एवं व्याख्यानं सम्पन्नम्।